श्री गणेशाय नमः। अथ श्री ऋणहर्ता गणेशस्तोत्रम् विनियोगः। ॐ अस्य श्री ऋणहर महागणपतिस्तोत्रस्य सदाशिवऋषिः अनुष्टुप् छन्दः श्री ऋणहर महागणपतिर्देवता ग्लौं बीजं गह शक्तिः गौं कीलकां मम ऋणनाशने जपे विनियोगः। ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टां ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धैः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धैः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फलन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धै सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फलन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फणन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फणन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धै सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धै सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फणन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धै सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फणन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धै सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशां करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फलन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धै सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फलन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धै सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धै सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धै सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फलन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धै सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धै। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फणन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। शशिनां कान्तिविद्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशां करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फणन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ति ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासां प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्म्यावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनां स्मृतिमात्रतः। श्रीसिद्धिविनायकाय नमः।